आरम्भं कुरु। स्वरतः वर्णतो वा यदि वैपरीत्यं भवति तर्हि तेन विपरीतार्थः आगच्छति। स्वरतो वर्णतो वा यथेन्द्रशत्रुर्वर्धस्व इति किल। गतदिने मया तथैव कृतम्। आमन्दबुद्धिवेद्यात्वं प्रसिद्धात्वम् इति स्थाने अमन्दबुद्धिवेद्यात्वम् इति क्रमवशात् दृष्ट्वा तथैव समन्वयः कृतः। इदानीं तस्य शुद्धिः क्रियते। आमन्दबुद्धिवेद्यात्वं प्रसिद्धात्वम्, सहृदयहृदयवेद्यात्वम्, अप्रसिद्धात्वम्। आमन्दबुद्धिवेद्यत्वं प्रसिद्धत्वं, वेद्यात्वं तर्हि प्रसिद्धात्वं, वेद्यत्वं प्रसिद्धत्वं। मम लक्षणाविषये लक्षणा तावत् सर्वैः दार्शनिकैः लक्षणावृत्तिः सर्वैः दार्शनिकैः अङ्गीकृता वर्तते। वैयाकरणैरपि अङ्गीकृता, परन्तु नागेशभट्टेन तद्विषये किञ्चित् अस्वारस्यं प्रकटितवान्। लक्षणवृत्तिरपि अभिधायामेव अन्तर्भवति, शक्तावेव अन्तर्भवति, शक्त्यैव लक्ष्यार्थोऽपि प्राप्तुं शक्यते। कथं शक्यते इत्युक्तौ सर्वे सर्वार्थवाचकाः इति भाष्यं वर्तते। सति तात्पर्ये सर्वेषां शब्दानां सर्वार्थवाचकत्वम्, अतः शक्त्यैव अयमपि अर्थः लभ्यते इत्युक्तम्। तर्हि घटशब्दात् पटरूपार्थः लभ्यते वा इत्युक्तौ तस्य समाधानमुक्तं सति तात्पर्ये इति। शक्तिः विधा प्रसिद्धा शक्तिः एवं अप्रसिद्धा शक्तिः। प्रसिद्धशक्तिः कैः ज्ञायते, अप्रसिद्धशक्तिः केषां कृते इत्युक्तौ तत्र अंशद्वयं प्रतिपादितं नागेशभट्टेन। किमिति? आमन्दवेद्यत्वं प्रसिद्धत्वम्, आमन्दवेद्यात्वं प्रसिद्धात्वम्, अथवा आमन्दबुद्धिवेद्यात्वं। नाम आङ् इति आङ् मर्यादाभिविद्योः तावत्पर्यन्तं, मन्दपर्यन्तम्, अर्थात् सामान्यजनापि वेदितुं प्रभवन्ति तादृशी शक्तिः प्रसिद्धा शक्तिः। केवलं सहृदया एव, नाम किञ्चित् उत्तमाः मन्दबुद्धयः ज्ञातुं न प्रभवन्ति, प्ररोचनया ज्ञातुं प्रभवन्ति। अतः सहृदयहृदयवेद्यत्वम् अप्रसिद्धत्वं शक्तेः विशेषणम्। अतः सहृदयबुद्धिवेद्यात्वम् अप्रसिद्धात्वम् इति एवं रीत्या भेदः प्रादर्शयत् नागेशभट्टः। अतः अमन्दा इत्यस्य स्थाने आमन्दः इति भवतु। लक्षणः समाप्ता। वृत्तिः त्रिधा इत्युक्तं। शक्तिः, लक्षणा, व्यञ्जना च। शक्तेः अपरं नाम सर्वैरपि व्यवह्रियते अभिधा वृत्तिः इति। तत्र का नाम शक्तिः इति विषये मतभेदाः प्रदर्शिताः। नैयायिकानां मते इच्छाशक्तिः, इच्छा नाम ईश्वरेच्छाशक्तिः, नव्यनैयायिकमते इच्छाशक्तिः इति मतद्वयमस्ति। ईश्वरेच्छाशक्तिः अथवा इच्छाशक्तिः इति।
इच्छा नाम ईश्वरसम्बन्धिनी इच्छा। यदि इच्छायाः शक्तित्वम् अङ्गीक्रियते, शक्तिः सम्बन्धः, इच्छायाः अपि सम्बन्धत्वं वक्तव्यम्, इच्छायाः सम्बन्धत्वं घटते वा इति प्रश्नः आगतः। सम्बन्धस्य लक्षणम् उक्तं। सम्बन्धो नाम इष्टत्वे सति सम्बन्धि भिन्नत्वे सति विशिष्टबुद्धिनियामकत्वम्, आश्रयतानियामकत्वम् अंशत्रयमस्ति। इष्टत्वे सति सम्बन्धि भिन्नत्वे सति। द्विष्टत्वम् इच्छायाः द्विष्टत्वं वर्तते, सम्बन्धि भिन्नत्वं वर्तते, परन्तु आश्रयता नियामकत्वं नास्ति। यथा संयोगः संयोगवान् घटः संयोगवद्भूतलम् इति वर्तते, तथैव नाम आश्रयता नियामकः संयोगः भवति। तद्वत् इच्छावत् पदम् इच्छावान् अर्थः इति एवं रीत्या इच्छावत्वं पदे इच्छावत्वम् अर्धे वा इति तथा अनुभवः नास्ति। यदि नास्ति तर्हि विशिष्टबुद्धिनियामकत्वं नास्ति। विशिष्टबुद्धिः नाम इच्छावती इच्छावत् पदम् इति बुद्धेः नियामकत्वं नियामकः न भवति। संयोगः यथा भवति तथा नियामिका इच्छा न भवति। अतः इच्छायाः सम्बन्धत्वं नास्ति इति रस्य शक्तेः स्वरूपं किं प्रदर्शितं? वाच्यवाचकभावापरपर्याया वाच्यवाचकभावापरपर्याया शक्तिः इत्युक्तं। शक्तेः स्वरूपं वाच्यवाचकभावः। शक्तेः नियामकं शक्तेः ग्राहकं किं भवति इत्युक्तौ तादात्म्यं भवति। शक्तेः ग्राहकं तादात्म्यं भवति। तादात्म्यं नाम तद्भिन्नत्वे सति तदभेदेन प्रतीयमानत्वं। नाम भेदबुद्धिः वर्तते, एवमेव अभेदबुद्धिरपि वर्तते। अभेदस्तावत् आरोपितः काल्पनिकः आरोपितः, वास्तविकः भेदबुद्धि। एवञ्च तादात्म्यं शक्तिग्राहकं भवति। तादात्म्यं इतरेतराध्यासमूलकं भवति। इतरेतराध्यासेन तादात्म्यं, तादात्म्येन शक्तिः इति क्रमः वर्तते। इतरेतराध्यासः नाम एकस्मिन् अन्यस्य आरोपः, नाम इदमपि भ्रान्तिज्ञानं जातं। कथं? यत् पदं स एव अर्थः, योऽयमर्थः तदेव पदं। यत् पदं स एव अर्थः इति नाम पदस्य तदर्थस्य च आरोपः नाम अभेदः उच्यते। वास्तविकः नास्ति, काल्पनिकः अभेदः उच्यते। पदार्थयोः इतरेतराध्यासः, अध्यासः नाम आरोपः, आरोपः नाम भ्रमात्मकं। यदि आरोपः क्रियते तर्हि तज्ज्ञानं भ्रान्तिरूपं भवति, भ्रमात्मकं भवति। एवञ्च इतरेतराध्यासमूलक तादात्म्य ग्राहिका शक्तिः इति सिद्धान्तः प्रदर्शितः। एवं शक्तिं निरूप्य तत्र अनेकार्थस्थले ग्राहकाः के वर्तन्ते इति तत्र सौलभ्यमेव वर्तते संयोगो विप्रयोगस्य। तदनन्तरं द्वितीया वृत्तिस्तावत् लक्षणावृत्तिः। तत्र लक्षणावृत्तिविषये प्रथमतः नैयायिकमतं प्रदर्श्य, तदनन्तरं मीमांसकमतं प्रदर्श्य, तदुत्तरं वस्तुतः लक्षणायाः अवसरः नास्ति इति सिद्धान्तितम्। तत्र नैयायिकमत विवरणसन्दर्भे नैयायिकैरुक्तं स्वशक्यसम्बन्धो लक्षण, तदेव शक्यसम्बन्धः लक्षण इति।
स्वशक्यसम्बन्धः स्वशक्य यत् गङ्गायां घोषः इत्यत्र शक्तं यत् पदं वर्तते तस्य यो अर्थः तादृश अर्थेन साकं सम्बद्धः यः भवति सः लक्ष्य तत्र इदं पदं लक्षकं भवति। गङ्गायां घोषः इत्यत्र गङ्गापदेन शक्यार्थः प्रवाहः उच्यते। तत्र प्रवाहे घोषः इत्यर्थस्तावत् बाधितः अर्थात् अन्वयस्य अनुपपत्तिः। अन्वयः नाम पदार्थानां परस्पर संसर्गः। रामो गच्छति रामकर्तृकं गमनम् इति रामस्य तत्र धात्वर्थे अन्वयः भवति येन केनचित् सम्बन्धेन। एवं रीत्या पदार्थानां परस्परं संसर्गः एव अन्वयपदेन उच्यते। परस्परसंसर्गः। इदानीं सम्बद्धः प्रवाहस्य तीरस्य च सम्बन्धस्तावत् सामीप्यं। प्रवाह समीपे तीरं वर्तते अतः गङ्गापदेन तीरं लक्ष्यते इति तीरे प्रवाहः इति नैयायिकैः उपपादितं वर्तते। तत्र लक्षणा निमित्तानि कानि केन कैः निमित्तैः सहकारिकारणैः लक्षणायाः प्रवृत्तिः इत्युक्तौ तत्र षट् प्रकाराः उक्ताः। तास्यं ताद्धर्म्यं तत्सामीप्यम् एवं रीत्या तत्र कतिचन धर्माः उक्ताः। तदुत्तरं लक्षणायाः वास्तविकतया प्रवृत्तौ बीजं किम् इत्युक्तौ तत्र त्रयं प्रदर्शितं। मुख्यार्थबाधः, अन्वय अनुपपत्तिः, रूढिः अथवा प्रयोजनम्। एतत् त्रिषु तत्वे एव त्रयाणां तत्वे एव लक्षणायाः प्रवृत्तिः भवति। प्रथमतः एतत् त्रयम् आधारीकृत्यैव आश्रित्यैव लक्षणायाः प्रवृत्तिः। तदनन्तरं कुत्र अस्य इदं लाक्षणिकं पदं कस्मिन् अर्थे लक्ष्यं भवति, लक्ष्यार्थबोधकं भवति इत्युक्तौ तास्यं ताद्धर्म्यम् एते धर्माः तदनन्तरम् अस्माभिः आलोच्यन्ते इति एवं रीत्या प्रतिपादितं वर्तते। तदनन्तरं नैयायिकाः पदशक्तिवादिनः इति स्वशक्य सम्बन्धः लक्षणा इत्युक्तौ वाक्यशक्तिवादिनः मीमांसकाः भवन्ति। तत्र विप्रतिपत्तिः आगच्छति। अतः तैः किमुक्तं शक्य इति पदं निष्कास्य स्वबोध्यसम्बन्धो लक्षणा इति मीमांसकैरुक्तं। तत्र वैलक्षण्यं किमपि नास्ति। तत्रापि किमर्थं स्वबोध्यसम्बन्धो लक्षणा इति वक्तव्यम् इत्युक्तौ बहूनि उदाहरणानि प्रदर्शितानि। गभीरायां नद्यां घोषः इत्यारभ्य। तदुत्तरं नागेशभट्टेन वस्तुतः अस्याः लक्षणायाः लक्षणावृत्तेः अवसरः नास्ति। कुतः अस्माकं भाष्यं वर्तते सति तात्पर्ये सर्वे सर्वार्थवाचकाः। सर्वेषामपि शब्दानां सर्वार्थवाचकत्वं तत्रापि मतभेदः वर्तते। मञ्जूषायां तत्तु प्रतिपादितं वर्तते। परमलघुमञ्जूषा दृष्ट्या एतदेव भवतु। तत्र किमुक्तं सर्वे सर्वार्थवाचकाः इत्युक्तं किल, तत् कथं सङ्गच्छते इत्युक्तौ अस्मदादिदृष्ट्या न किन्तु योगिदृष्ट्या सर्वे सर्वार्थवाचकाः इत्युक्तम्। अत एव नागेशभट्टेन अत्र किं योजितं सति तात्पर्ये इत्युक्तं। नो चेत् सर्वेषां शब्दानां सर्वार्थवाचकत्वम् इत्युक्तौ तत्र महान् कोलाहलः स्यात्। अतः सति तात्पर्ये इति। एवञ्च कथं लभ्यते, भ्रमः जायेत किल इत्युक्तौ गङ्गापदेन तीररूपार्थः कथं लभ्यते अस्माकं कृते, प्रवाहे शक्तिः प्रसिद्धा किल इति संशयः आगतः। तदर्थं समाधानद्वयमुक्तं। समाधानद्वयं न, तदर्थं समाधानमुक्तं। शक्तिः
प्रसिद्धा वर्तते, एका प्रसिद्धा शक्तिः, अन्या अप्रसिद्धा शक्तिः। प्रसिद्धा शक्तिस्तावत् सामान्यजनपर्यन्तं प्रसिद्धा शक्तिः अनुस्यूततया वर्तते। अर्थात् सामान्यजना अपि प्रसिद्धां शक्तिं ज्ञातुं प्रभवन्ति। अतः उत्तमादारभ्य सामान्यजनपर्यन्तं गङ्गायां घोषः इत्युक्तौ प्रवाहे घोषः इति बोधो जायते। ये सहृदयाः किञ्चिदुत्तमाः मंद अपेक्षया ते जानन्ति अत्र अन्वयानुपपत्तिः वर्तते, मुख्यार्थस्य बाधः वर्तते, प्रयोजनं किञ्चिदपेक्ष्य वक्त्रा एवं प्रयोगः कृतः, अतः अत्र गङ्गापदं लाक्षणिकम्। अतः कुत्र लक्षणा वक्तव्या, रूढितः प्रयोजनाद्वा इति प्रयोजनं वर्तते, अतः सामीप्यसम्बन्धेन गङ्गापदं तीरे लाक्षणिकम् इति सहृदय बुद्धि वेद्यात्वम् अप्रसिद्धात्वम् इति एवं रीत्या लक्षणायाः विवरणं कृतं नागेशभट्टेन। तावत्पर्यन्तं यः यदुक्तं तत् अनूदितम्। तिसृषु वृत्तिषु तृतीया वृत्तिः भवति व्यञ्जन। व्यञ्जन नैयायिकैः नाङ्गीकृतम्, अन्यैः प्रायशः सर्वैरपि व्यञ्जना अङ्गीकृता। मीमांसकानां कृते आवश्यकता नास्ति, अवसरः नास्ति, अतः तन्मतं मास्तु। आलङ्कारिकानां हृदयं भवति व्यञ्जनावृत्तिः। यदि व्यञ्जना नास्ति तर्हि ध्वनिरेव नास्ति, आत्मा तदेव वक्तुं नैव शक्यते। अतः व्यञ्जनावृत्तिः आलङ्कारिकानां हृदयभूतं भवति। व्याकरणैरपि व्यञ्जनावृत्तिः आश्रिता वर्तते, व्याकरणानामपि वैयाकरणैरपि अङ्गीकृता वर्तते, सा नाम व्यञ्जन। परन्तु नैयायिकैः व्यञ्जनावृत्तिः नाङ्गीकृता। एकम् उदाहरणं वदामि। व्यञ्जनावृत्तेः का वा आवश्यकता इति। पञ्चवादनं जातम् इति मया उक्तम्। पञ्चवादनं जातम् इत्युक्तौ भवन्तः सर्वे किं जानन्ति? पाठस्य अद्यतनपाठस्य परिसमाप्तिर्जाता। या उक्तं वा अद्यतनपाठस्य परिसमाप्तिः जाता इति? पञ्चवादनं जातं तावन्मात्रम् उक्तं। तर्हि अयमर्थः कथं लभ्यते इति। अथवा सप्तवादनं जातम्, अष्टवादनं जातं प्रातः इति केनचित् सुहृदा उक्तं। को वा अर्थः मनसि आगच्छति? अल्पाहारार्थं गन्तव्यम्। दशवादनं जातं स्वापः इति कश्चन गतोस्तमर्कः इति आलङ्कारिकानाम् उदाहरणम्। गतोस्तमर्कः सूर्यास्तमयः जातः। बहूनां कृते बहवः अर्थाः। युद्धम् इत्युक्तौ धार्मिकं युद्धं प्रावर्तत पूर्वकाले, इदानीन्तने काले न। इदानीन्तनकाले अर्धरात्रावेव युद्धस्य तत्र अस्त्राणां शस्त्राणां प्रयोगः। गतोस्तमर्गः सूर्यास्तमयः जातः, तर्हि यदि युद्धस्थलं भवति तर्हि युद्धं स्थगनीयम् इति भावना आगच्छति। गतोस्तमर्कः यदि वणिजः वर्तन्ते, ओहो सूर्यास्तमयः जातः, इदानीं तावत् करेण्ट् वर्तते, पूर्वस्मिन् काले तथा नास्ति किल, केवलं तैलदीपाः एव वर्तन्ते। अतः गतोस्तमर्कः इत्युक्तौ शाप् बन्द् कार्यम् एवम् इति तेषां भावना वर्तते। यदि सन्ध्यावन्दनार्थं प्रवृत्तः कश्चन यदि बालः वर्तते तर्हि पिता वदति गतोस्तमर्कः इति, तर्हि सन्ध्यावन्दनादिकम् आचरणीयम् इति सः जानाति। अयमर्थः कथम् आगच्छति?
गतोऽस्तमर्कः इति तावन्मात्रमेव अस्ति। तदर्थं व्यञ्जनाव्यापारः एतादृश अर्थात् शक्यार्थलक्ष्यार्थभिन्न अर्थान्तर सम्पादनाय व्यञ्जनावृत्तिः आवश्यकी इति व्यञ्जनायाः आवश्यकता बहुत्र स्थलेषु वैयाकरणैः आलङ्कारिकैरपि बहुत्र प्रतिपादितं वर्तते। तर्हि नैयायिकस्थले कथम्? एकं श्लोकं व्यञ्जनावृत्तेः सम्बद्धा एव विषयाः मया अप्रस्तुतं किमपि नोच्यते। नैयायिकमते व्यञ्जनावृत्तिः नास्ति, तर्हि तत्र कथम् इति प्रश्नः आगच्छति। ते अनुमानवादिनः अनुमानप्रमाणेनैव सर्वं ते साधयन्ति। यत् व्यञ्जनावृत्त्या अस्माभिः साध्यते नाम सम्पाद्यते तत्सर्वम् अनुमानप्रमाणेनैव लभ्यते इति तेषाम् आशयः। अनुमानप्रमाणम् इत्युक्तौ तत्र पक्षः अपेक्ष्यते, साध्यम् अपेक्ष्यते, हेतुः अपेक्ष्यते। अनुमानस्य आकारः वर्तते यत्किञ्चित् पक्षक, यत्किञ्चित् साध्यक, यत्किञ्चित् हेतुकः भवति। पर्वतः वह्निमान् धूमात् इति। पर्वतः वह्निमान् धूमात् इति अनुमानाकारः भवति। पर्वतपक्षक, वह्निसाध्यक, धूमहेतुकः अनुमानाकारः। तत्सर्वं किमर्थमुच्यते? व्यञ्जनायाः विषकलिततया ज्ञानार्थं प्रथमतः नैयायिकानां मतम् अस्माभिः अवश्यं ज्ञातव्यम्। तत्र अनुमानं द्विविधं भवति। स्वार्थानुमानं, परार्थानुमानम् इति अनुमानं द्विविधम्। स्वार्थानुमानं, परार्थानुमानं। स्वार्थानुमानं नाम स्वस्य कृते यदि तर्हि तत् स्वार्थानुमानं। कश्चन पर्वतसमीपं गतः, पर्वते धूमं दृष्टवान्। ततः पूर्वमेव महानसं प्रति गतः, तत्र धूमं दृष्टवान्, वह्निं प्रति दृष्टवान्। तर्हि तदानीं वह्निधूमयोः साहचर्यनियमः वर्तते, साहचर्यं वर्तते इति ज्ञातवान्। साहचर्यनियम एव व्याप्तिपदेन उच्यते। साहचर्यनियमः धूमवन्योः उभयोरपि सहचरितत्वं साहचर्यनियमः अयं व्याप्तिपदेन उच्यते। नाम कथं तत्र तस्य विवरणं भवति? यत्र यत्र धूमः तत्र तत्र वह्निर्भवति इति साहचर्यनियमः। इति पूर्वं तस्य काचित् व्याप्तिः जाता, काचित् व्याप्तिः तस्य जाता। तदनन्तरं सः पर्वतसमीपं गतः, कैजुअली पर्वतसमीपं गतः। पर्वते धूमं दृष्टवान्। यदा धूमं दृष्टवान् तदा व्याप्तिं स्मरति। पूर्वम् अनुभूता व्याप्तिः, यत्र धूमस्तत्राग्निः इति अनुभूता या व्याप्तिः वर्तते, व्याप्तिः स्मर्यते। प्रथमतः धूमं दृष्टवान्, तदानीं किं धूमवान् पर्वतः इति ज्ञानं जातं। तदुत्तरं व्याप्तिं स्मरति। कथं? यत्र यत्र धूमः तत्र तत्र वह्निः। अत्र धूमः अस्ति, तर्हि वह्निरपि भाव्या इति मनसि भावना आगता। व्याप्तिस्मरणानन्तरं परामर्शः जायते।
परामर्शः नाम साध्यव्याप्यहेतुमान् पक्षः अस्य साध्यव्याप्यहेतुमान् पक्षः अयं परामर्शः वह्निः व्याप्य धूमवान् पूर्वं किमुक्तं यत्र धूमः वर्तते तत्र वह्निः वर्तते यत्र वह्निः न भवति तत्र धूमः अपि न भवति यदि वह्निः अस्ति धूमः अस्ति इति नास्ति यदि वह्निः न भवति धूमोऽपि न भवति व्याप्यं नाम बहुत्र स्थलेषु वैयाकरणग्रन्थेषु आगच्छति व्याप्यं व्यापकम् इति व्याप्यं नाम न्यूनदेशवृत्ति सामान्यपरिभाषया कथनीयं चेत् न्यूनदेशवृत्तित्वं व्याप्यत्वं व्यापकत्वं नाम अधिकदेशवृत्तित्वं व्यापकत्वं तदेव न्यायपरिभाषया वक्तव्यं चेत् व्यापकत्वं नाम तदधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगित्वम् इति तावत्पर्यन्तम् आवश्यकता नास्ति व्यापकत्वं नाम अधिकदेशवृत्तित्वं व्याप्यत्वं नाम न्यूनदेशवृत्तित्वम् अधिकदेशेषु वह्निधूमयोः मध्ये कः वर्तते वह्निः वर्तते वह्नि अभावस्थले धूमः यदि धूम अभावस्थलेपि वह्निः वर्तते वह्निस्थले सर्वत्र धूमः भाव्यः इति नियमः नास्ति अतः व्यापकत्वं वह्नेः वह्निः व्यापकः भवति व्याप्यः कः भवति व्याप्यः नैयायिकाः आगताः व्याप्यः धूमः भवति व्याप्यः धूमः भवति अतः वह्नि व्याप्यः कः भवति धूमः यदि वह्निर्न भवति तर्हि धूमोऽपि न भवति यदि वह्निरस्ति धूमः अस्ति इति नियमः नास्ति यदि धूमः वर्तते तर्हि अवश्यं तत्र वह्निः वर्तते अतः वह्नेः व्यापकत्वं धूमस्य व्याप्यत्वम् अतएव परामर्शस्य आकारः मया कथमुक्तः धूमव्याप्यवह्निमान् इति नोक्तं वह्निव्याप्य धूमवान् पर्वतः व्याप्तिस्मरणानन्तरं परामर्शः जातः यदि वह्निव्याप्य धूमवान् इत्युक्तौ यदि वह्निर्न भवति तर्हि धूमोऽपि न भवति वह्निर्न भवति धूमोऽपि न भवति परन्तु अत्र धूमः वर्तते एवञ्च धूमस्य सत्त्वेन तदनन्तरं का वा भावना जायते पर्वतः वह्निमान् अयं सिद्धान्तः इयमेव अनुमितिपदेन उच्यते इयं नैयायिकानां प्रक्रिया भवति एतत् स्वार्थानुमानम् इदानीं परार्थानुमानं भवता अनुभूतं तत्तु मत्कृते वक्तव्यं पर्वतसमीपं गच्छ तत्र धूमः वर्तते धूमेन वह्निः अनुमातुं शक्यते इति भावनया परः यथा अनुमातुं प्रभवति तथा अनेन वक्त्रा कर्तव्यं भवति तत्तु परार्थानुमानं स्वार्थानुमानं परार्थानुमानं स्वयमेव हेतुना साध्यम् अनुमाय परं प्रति बोधयति तत्तु किं भवति परार्थानुमानं परार्थानुमाने परार्थानुमानम् इत्युक्तौ महानसं प्रति अयं न गतः अतः व्याप्तिस्मरणं नास्ति परामर्शः नास्ति यदि व्याप्तिः स्मर्यते तदानीमेव परामर्शः इदानीं किमपि नास्ति एतदर्थं किञ्चित् प्रोसीजर् वर्तते तदेव पञ्चावयववाक्यानि पञ्चावयव
वाक्यस्य आवश्यकता वर्तते। प्रतिज्ञा हेतुः उदाहरणम् उपनय निगम पञ्चावयवाः। तत्र वक्ता कथयति पञ्चावयववाक्यं प्रयुङ्क्ते। पञ्चावयवाः प्रथमतः प्रतिज्ञा पर्वतो वह्निमान् एवं प्रतिज्ञा भवति, परन्तु तत्र वह्निः न दृष्टा। प्रतिज्ञा पर्वतो वह्निमान् इति प्रतिज्ञा कृता, कथम् अनुमातुं शक्यते इत्युक्तौ तदुत्तरकाले 4 वाक्यानि वर्तन्ते। प्रतिज्ञा हेतुः धूमवत्वात्, पर्वतो वह्निमान् धूमवत्वात् हेतुः वर्तते, धूमः हेतुः धूमवत्वात् इति। तदनन्तरं प्रतिज्ञा हेतु उदाहरणं वक्तव्यं। यदि उदाहरणं व्यञ्जनायाः व्यञ्जनावृत्य व्यङ्ग्यार्थः बोध्यते इत्युक्तौ तावन्मात्रेण तृप्ताः न भवन्ति। तदर्थम् एकम् उदाहरणं वक्तव्यं, तदर्थमेव उक्तं गतोस्तमर्कः इति। एवमेव अत्र दृढीकरणाय उदाहरणं वक्तव्यं। किम् उदाहरणं भवितुमर्हति इत्युक्तौ यो धूमवान् सः अग्निमान् वह्निमान् इति। यद्यत् धूमवद् भवति तत्तत् सर्वं वह्निमद् भवति, यथा महानसः इति प्रतिपादयति, उदाहरणं वदति। उदाहरण प्रदर्शनानन्तरं प्रतिज्ञा हेतु उदाहरण तदनन्तरम् उपनयवाक्यम् अपेक्ष्यते। उपनयवाक्यः तथा च अयम् यतः यतः यत्र यत्र धूमः तत्र तत्र वह्निः, यदि वह्निर्न भवति तर्हि तत्र धूमोऽपि न भवति। तादृश वह्निव्याप्य धूमवान् अयं पर्वतः, तथा च अयम् इत्यनन्तरं प्रतिज्ञा हेतु उदाहरण उपनय अनन्तरं निगमनं, तदनन्तरं तत्र अनुमितिः जायते। तस्मात् वह्निव्याप्य धूमवत्वात् अयं पर्वतः वह्निमान्। एवं रीत्या एतत्तु परार्धानुमानं। तत्र पञ्चावयववाक्यानां उपयोगः प्रयोगः अपेक्ष्यते। इदानीं व्यञ्जनावृत्तिविषये पश्यामः। तत्र वैयाकरणैः एवं आलङ्कारिकैरपि का व्यञ्जनावृत्तिः अङ्गीकृता वर्तते, परन्तु नैयायिकैः व्यञ्जनावृत्तिः नाङ्गीक्रियते। व्यञ्जनावृत्तिनिराकरणाय महिमभट्टः व्यक्तिविवेकग्रन्थं रचयामास। एतावत् परिमाणकः केवलं न्यायशैली, तत्र प्रतिज्ञा हेतु, तत्र स्वार्थानुमानं कथं, परार्थानुमानं कथं, यावन्तः श्लोकाः व्यङ्ग्यार्थप्रतिपादनाय आलङ्कारिकैः प्रदर्शिताः, तत्र सर्वत्रापि व्यङ्ग्यार्थः अनुमीयते, विषकलिततया सर्वं प्रतिपादितम्। तत्र अनुमानप्रमाणेनैव व्यङ्ग्यार्थः लभ्यते। एकम् उदाहरणं वदामि। आलङ्कारिकाः इत्युक्तौ वैयाकरणाः अपि व्यञ्जनावृत्तिः उभाभ्यामपि अङ्गीकृतम्। आलङ्कारिकैः एकः सुन्दरः, अत्यन्तं सुन्दरः एकः श्लोकः प्रदर्शितः काव्यप्रकाशे। भ्रमधार्मिक कश्चन धार्मिकः इत्युक्तौ इतस्ततः पश्यति, अधः किमपि वर्तते वा इति पश्यति, जलं प्रक्षाल्य तत्र अग्रे गच्छति स्म। तादृशः धार्मिकः। देवालयं प्रति गन्तव्यं, दूरे देवालयः वर्तते, प्रतिदिनं तत्र गत्वा पूजादिकं निर्वोढव्यं। तत्र
तत्र तत्र सर्वं कथं वर्तते अरण्य इत्युक्तौ अरण्य इति नास्ति महान्तः वृक्षाः तत्र वर्तन्ते निगूढस्थानं भवति रहस्यप्रदेशः भवति यदि रहस्यप्रदेशः तर्हि जनसञ्चारः तत्र न भवति यदि जनसञ्चारः न भवति तर्हि बहूनां कृते बहुधा उपकाराय कल्पते यदि पठनार्थं प्रवर्तन्ते तर्हि तत्र गत्वा तत्र रहसि तत्र पठितुं शक्यते चिन्तनं कर्तुं शक्यते एवमेव नायिका नायकयोः रहस्यप्रदेशः तत्र मेलनं तेषां कृते उपयुक्तं भवति उपयुक्ततरं भवति तत् स्थानं परन्तु अयं प्रतिदिनं गच्छति यदि प्रतिदिनं गच्छति प्रातः 5 एव गच्छति स्म तर्हि अयं प्रतिदिनं आगच्छति चेत् अस्माकं कृते प्रतिबन्धकं भवति यः कोऽपि न पश्यति तादृशं स्थानम् अपेक्ष्यते नायिका नायकयोः इदानीं तादृशं स्थानं भग्नम् अतः कश्चन अथवा काचित् एकम् उपायम् आलोच्य तस्य समीपे कश्चन धार्मिकः वर्तते किल धार्मिकस्य समीपे वदति भ्रम धार्मिक हे धार्मिका भ्रम निस्सन्देहं गच्छ सन्देह्यते भवान् सन्देहः मास्तु गच्छ विश्रब्धः विश्वस्तः सन् गच्छ तम् एवं वदति भवान् तावत् शुनकं दृष्ट्वा बिभेति किल शुनकं दृष्ट्वा बिभेति भवान् परन्तु स शुनकः अद्य मारितः स शुनकः अद्य मारितः अतः शुनकात् भीतिः मास्तु मारितस्तेन केन मारितः इत्युक्तौ कुत्र मारितः गोदावरी कच्छ निकुञ्ज वासिना निकुञ्जे बुशेस् तत्र निवसति कः निवसति दृप्तसिंहः वृद्धसिंहः नास्ति दृप्तसिंहः यदि पश्यति मनुष्यं तर्हि झटिति आक्रमति दृप्तसिंहेन कीदृशः सिंहः तत्रैव गोदानदी कच्छ निकुञ्जवासिना तेषां निवासस्थानं तदेव तत्रैव वसति तेन अयं शुनकः मारितः अतः शुनकात् भीतिः नास्ति किल अतः विश्रब्धः विश्वस्तस्तन् भ्रमणं कुरु इत्युक्ते अर्थात् अत्र शुनकभीरुः शुनकात् बिभेति सिंहात् बिभेति वा न वा इति अन्यः विषयः शुनकात् बिभेति गच्छ इत्युक्तं गच्छ इत्युक्तौ गन्तुम् अयं प्रभवति वा न वा तावत् अत्र वाच्यार्थः कः भवति अयं शुनकः दृप्तसिंहेन मारितः अतः यथेच्छं त्वं भ्रमणं कर्तुं योग्योऽसि इति वाच्यार्थः भवति दृप्तसिंहेन मारितः शुनकः परन्तु तत्र किं वर्तते सिंहः वर्तते शुनकादपि बिभेति तर्हि किमुत वक्तव्यं सिंहात् भीतिः न भवति वा कदाचित् न भवेत् तर्हि गन्तुं प्रभवति अर्थात् अत्र व्यङ्ग्यार्थः शुनकादपि बिभेति भीरुभ्रमण अयोग्यत्वम् अत्र युज्यते भीरुभ्रमण शुनकादपि भीरुभ्रमण अयोग्यत्वम् अत्र व्यङ्ग्यार्थः भवति
व्यञ्जनया लभ्यते। यदि व्यञ्जनावृत्तिः न स्वीक्रियेत तर्हि एतादृशः अर्थः कथं मनसि आगच्छति? अतः व्यञ्जनावृत्तिः अपेक्ष्यते इति आलङ्कारिकाणां वैयाकरणानां च मतं भवति। परन्तु नैयायिकाः तूष्णीं नैव तिष्ठन्ति। ते वदन्ति अस्माकं तावत् पञ्चावयव वाक्यं वर्तते, पञ्चावयववाक्येनैव यथा पर्वतो वह्निमान् धूमवत्वात् यद्यद्धूमवत् स सः अग्निमत् महान्, एवं रीत्या पञ्चावयववाक्यप्रयोगेणैव अस्माभिरपि भीरुभ्रमण अयोग्यत्वं, शुनकादपि भीरुः भीरुभ्रमण अयोग्यत्वम् अनुमातुं शक्यते। अतः व्यञ्जनायाः आवश्यकता नास्ति। किमिति तत्र प्रतिज्ञा अपेक्ष्यते। गोदावरीतीरं भीरुभ्रमण अयोग्यम् इति प्रतिज्ञा भीरुभ्रमण अयोग्यं। भीरुः तत्र अटितुं नैव प्रभवति। हेतुः वक्तव्यः। हेतुः सिंहोपलब्धेः सिंहवत्वात् प्रतिज्ञा वर्तते। हेतुः सिंहवत्वात् हेतुः वर्तते। तर्हि उदाहरणं योऽयं धूमवान् सः अग्निमान् वह्निमान् इतिवत् यद्यत् भीरुभ्रमण योग्यं तत्तत् भयकारणाभाववत्। यदि भीरुः अटितुं कुत्र प्रभवति? यदि भयकारणं नास्ति। यद्यत् भीरु तत्र समयः गच्छति। अन्वयव्यतिरेकी केवलव्यतिरेकी अन्वयव्याप्तिः व्यतिरेकव्याप्तिः कालान्तरे यदि अवकाशः वर्तते तत्सन्दर्भे अहं वदामि। यद्यत् भीरुभ्रमणयोग्यं तत्तत् भयकारणाभाववत्। भयकारणं वर्तते। कुत्र विना भीतिं वयं अटामः? गृहं। यथा गृहे सिंहः वर्तते वा? न वर्तते। अतः उदाहरणं भवति यथा गृहम्। इदानीं प्रतिज्ञा उक्ता, हेतुः उक्त, एवं उदाहरणमुक्तं। तदनन्तरं प्रतिज्ञा हेतु उदाहरण उपनयवाक्यं न चेदं तथा इति किल। इदम् इत्युक्तौ गोदावरी तीरं न तथा भयकारणाभाववत् न भयकारणवत् न तथा भयकारणाभाववत् न नाम भयकारणवत् गोदावरी तीरं। कुतः? सिंहोपलब्धेः सिंहसत्वात्। एवं उपनयवाक्यं तस्मात् तथा तस्मात् सिंहवत्वात् तथा भीरुभ्रमण अयोग्यम्। एवञ्च गोदावरी तीरं भीरुभ्रमण अयोग्यं धार्मिककर्तृक भ्रमण अयोग्यं। धार्मिक इति साक्षात् नैव वदति, भीरुभ्रमण अयोग्यम्। अयं धार्मिकोऽपि भीरुरेव। कुतः? शुनकादपि बिभेति। अतः भीरुभ्रमण अयोग्यम् इति अनुमानप्रमाणेनैव अनुमातुं शक्यते इति। एवं रीत्या यद्यत् व्यङ्ग्यार्थप्रतिपादनं तैः आलङ्कारिकैः कृतं तत्र सर्वत्रापि अनुमानप्रमाणेनैव साधितं वर्तते। परन्तु आलङ्कारिकाः पुनः तूष्णीं तिष्ठन्ति वा? न। आलङ्कारिकैः पुनः तदुपरि व्यञ्जनावृत्तिः साधिता वर्तते। अनुमानप्रमाणमित्युक्तं, परन्तु अनुमानेन साधयितुं कः अपेक्ष्यते? हेतुः अपेक्ष्यते। पर्वते वह्निं साधयितुं हेतुः अपेक्ष्यते। पर्वतः वह्निमान् धूमात् इति हेतुः अपेक्ष्यते। मया उच्यते इदानीं पर्वतः
धूमवान् वह्नेः इत्युक्तम्। पर्वतो वह्निमान् धूमात् इति मया उच्यते। पर्वते वह्निः नैव साध्यते, पर्वते धूमः साध्यते। पर्वतः धूमवान् वह्नेः अयोगोलकं वर्तते, एवं कृतं तत्र औष्ण्यम् अनुभूतं, तर्हि अयोगोलकं धूमवत् वह्निमत्वात् इति मया उक्तम्। तर्हि अयोगोलकं धूमवत् इति अनुमितिः जायते वा न वा इति प्रश्नः। पर्वतो धूमवान् वह्निः न जायते। कुतः? हेतुः कीदृशः अपेक्ष्यते? सद्धेतुः अपेक्ष्यते। सद्धेतुः सद्धेतुः नाम दोषरहितः। दोषरहितः हेतुः अपेक्ष्यते। तर्हि दोषः धूमः इत्युक्तौ धूमे कश्चन दोषः वर्तते इति कथं ज्ञातुं शक्यते इत्युक्तौ दोषः कतिचन दोषाः नैयायिकैः उक्ताः। तस्य दोषस्य नाम हेत्वाभासः इति नाम। हेत्वा आभासः अयं हेतुवत् आभासते न तु तद्धेतुः। हेत्वाभासाः पञ्च वर्तन्ते। सव्यभिचार विरुद्ध सत्प्रतिपक्ष असिद्ध बाधिताः पञ्च हेत्वाभासाः। नाम तत्र पर्वतो धूमवान् वह्नेः इत्युक्तम्। व्यञ्जनाविषये एतत् सर्वं सम्यक् ज्ञातव्यम्। अत एव मया वारं वारम् उच्यते। मया यद् ज्ञातं तत् प्रकटनीयम् इति धिया नास्ति। व्यञ्जनावृत्तिविषये औट्लैन्स् यद्यत् वर्तन्ते तत् सर्वं ज्ञातव्यम्। तत्र पर्वतो धूमवान् वह्नेः इत्युक्तं, परन्तु तत्र अयं हेतुः सद्धेतुर्वा असद्धेतुर्वा इति अस्माभिः ज्ञातव्यम्। यत्र व्यभिचारादि दोषाः न वर्तन्ते सः हेतुः सद्धेतुः। व्यभिचारादि दोषग्रस्तः असद्धेतुः। व्यभिचारः नाम साध्याभाववद्वृत्तिः। यत्र साध्यं न वर्तते तत्रापि यदि हेतुः वर्तते अयम् असद्धेतुः। यदि साध्यं न वर्तते तत्र हेतोः हेतुरपि न भाव्यः। यत्र साध्यं न वर्तते तत्र हेतुः वर्तते चेत् सः हेतुः व्यभिचारी हेतुः नाम असद्धेतुः। प्रकृते पर्वतो धूमवान् पर्वतो धूमवान् वह्नेः। अत्र साध्यं किं? धूमः। धूमरहितस्थलम् एकं वदन्तु। सप्त अयोगोलकं। सप्तयोगोलकं तत्र धूमः नास्ति, परन्तु वह्निः अस्ति वा न वा? औष्ण्यम् अनुभूयते, वह्निः अस्ति। नाम साध्याभाववद्वृत्ति हेतुः जातः, वृत्तिः हेतुः जातः। तर्हि व्यभिचारदोषग्रस्तः। सव्यभिचारः व्यभिचारदोषग्रस्तः असद्धेतुः। अतः पर्वतो धूमवान् वह्नेः इत्युक्तौ वह्निरूपहेतुना पर्वते धूमः अनुमातुं नैव शक्यते इति हेत्वाभासाः वर्तन्ते किल। हेत्वाभासाः कैः उक्ताः? नैयायिकैः। नैयायिकानां हेत्वाभासान् प्रदर्श्य मम्मटभट्टः काव्यप्रकाशे भ्रमधार्मिका इत्यत्र भवान् अनुमानप्रमाणेन साधयितुं प्रभवति इति भवान् वदति। अत्रैव दोषः वर्तते। एतादृशाः असद्धेतवः। कथम् असद्धेतुत्वम् इत्युक्तो समयः गच्छति मास्तु। असद्धेतवः अतः अनुमातुं नैव शक्यते, नैव अनुमीयते। अतः तदर्थं व्यञ्जनावृत्तिः आवश्यकी इति काव्यप्रकाशे पञ्चमोल्लासे सुष्ठु मम्मटभट्टेन प्रतिपादितः वर्तते। यं विषयः व्यञ्जनावृत्तिः स्थापिता वर्तते।
इतोप्यधिकतया परमलघुमञ्जूषातः अधिकतया मध्ये लघुमञ्जूषायां किञ्चित् अधिकतया तत्र विवेचनं वर्तते। परन्तु मया ये विषयाः मया उक्ताः ते सर्वेपि सूक्ष्मतया उक्ताः विषयाः, बहवः विषयाः वर्तन्ते, अवश्यं व्यञ्जनावृत्तिनिरूपणसन्दर्भे ज्ञातव्याः वर्तन्ते। इदानीं नेक्स्ट् अथ व्यञ्जनानिरूपणम्। अथ अनन्तरम्, अधशब्दस्य बहवः अर्थाः वर्तन्ते। अथ व्यक्तिलक्षणनिरूपणानन्तरं व्यञ्जनावृत्तिः निरूप्यते। ननु आगतं वा? व्यञ्जनावृत्तेः निरूपणं क्रियते। ननु व्यञ्जना कः पदार्थः? उच्यते। व्यञ्जनावृत्तिः अनुमानप्रमाणेनैव व्यञ्जनावृत्तेः गतार्थता भवति वा न वा इति मनसि निधाय अनुमानप्रमाणेन व्यञ्जनावृत्तेः गतार्थता नास्ति इति सिद्धान्तयुतुं व्यञ्जनावृत्तेः स्वरूपं प्रदर्श्यते प्रकृते। ननु निश्चयः व्यञ्जना कः पदार्थः उच्यते। मुख्यार्थबाध निरपेक्ष बोधजनकः मुख्यार्थ संबद्ध असंबद्ध साधारणः प्रसिद्ध अप्रसिद्धार्थ विषयकः वक्त्रादि वैशिष्ट्य ज्ञान प्रतिभाद्युद्बुद्ध संस्कार विशेषः व्यञ्जना। संस्कार विशेषः व्यञ्जना। प्रतिभाद्युद्बुद्ध संस्कार विशेषः। व्यञ्जना किं करोति? अंतर्गत प्रतिभाम् उद्बोधयति। प्रतिभाद्युद्बुद्ध संस्कार विशेषः व्यञ्जना, व्यञ्जनावृत्तिः। व्यञ्जना तस्य स्वरूपं कीदृशं? मुख्यार्थबाध निरपेक्षः। लक्षणावृत्तौ तावत् मुख्यार्थस्य बाधः अपेक्ष्यते, अन्वय अनुपपत्तिः अपेक्ष्यते। अन्वय अनुपपत्तिः कदा भवति? यदा मुख्यार्थः ज्ञायते, मुख्यार्थस्य बाधः भवति। मुख्यार्थस्य बाधः नाम पदार्थान्तरेण साकम् अन्वयाभावः, अन्वये क्लेशः, अनुपपत्तिरूपः। यदि बाधः लक्षणावृत्तौ भवति, प्रकृते मुख्यार्थबाध निरपेक्ष बोधजनकः मुख्यार्थबाध सापेक्ष बोधजनकः लक्षणावृत्तिः। मुख्यार्थबोध निरपेक्ष बोधजनकः व्यञ्जनावृत्तिः। मुख्यार्थबाधम् अपेक्ष्या बोधं जनयति लक्षणावृत्तिः। मुख्यार्थबाधं निरपेक्ष्य बोधजनकः व्यञ्जनाव्यापारः। मुख्यार्थबाध निरपेक्ष बोधजनकः, तदनन्तरं मुख्यार्थ संबद्ध असंबद्ध साधारणः। मुख्यार्थ संबद्ध असंबद्ध साधारणः। अत्र अंशत्रयमस्ति। मुख्यार्थ संबद्धः, मुख्यार्थ असंबद्धः, मुख्यार्थ संबद्ध असंबद्ध उभयसाधारणम्। प्रथमः अंशः मुख्यार्थ निरपेक्ष बोधजनकः इति।
द्वितीयः मुख्यार्थ संबद्ध असंबद्ध साधारणः। द्वितीये अंशे त्रयः अंशाः वर्तन्ते। मुख्यार्थ संबद्धः, मुख्यार्थ असंबद्धः, मुख्यार्थ संबद्ध असंबद्ध साधारणः इति त्रयः विषयाः। तदनन्तरं प्रसिद्ध अप्रसिद्धार्थ विषयकः तृतीयः अंशः प्रसिद्धार्थ विषयकः अप्रसिद्धार्थ विषयकः। व्यञ्जनावृत्या प्रसिद्धः अर्थः बोध्यते, अप्रसिद्धोऽपि अर्थः अपि बोध्यते। प्रसिद्ध अप्रसिद्धार्थ विषयकः चतुर्थः अंशः वक्त्रादि वैशिष्ट्य ज्ञान प्रतिभाद उद्बुद्ध संस्कार विशेषः। वक्त्रादि वैशिष्ट्य ज्ञान प्रतिभादि उद्बुद्धः संस्कार विशेषः। वक्त्रादि वैशिष्ट्यात् तदेव अत्र उपनिबद्धं काव्यप्रकाशे वर्तते। वक्तृबोद्धव्यकाकूनां वाक्यवाच्यान्यसन्निधेः प्रस्तावदेशकालादेः वैशिष्ट्यात् प्रतिभाजुषां योऽर्थस्यान्यार्थधी हेतुः व्यापारो व्यक्तिरेव सा इति मम्मटभट्टेन निरूपितं वर्तते। अन्तिमपादं पश्यामः। यो अर्थस्य अन्यार्थधी हेतुः, यः अर्थस्य अन्यार्थधी हेतुः, अर्थस्य यः शक्यार्थः अन्यार्थधियं प्रति कारणं भवति, हेतुः भवति, सः व्यापारः व्यक्तिः। नाम यत्र शक्यार्थेन अन्यः अर्थः स च प्रसिद्धः वा भवतु अप्रसिद्धः वा भवतु स च वक्त्रादिवैशिष्ट्यात् प्रतिभाजुषां यस्य कस्यापि व्यङ्ग्यार्थस्य बोधः नैव भवति। ये प्रतिभाशालिनः, नाम प्रतिभा नाम प्रज्ञा नवनवोन्मेषशालिनी प्रज्ञा प्रतिभा मता इति अलंकार सर्वस्वे रुय्यकः। अलंकार सर्वस्वे रुय्यकेन उक्तं प्रज्ञा नवनवोन्मेषशालिनी अन्यत्रापि स्यात्, परन्तु प्रसिद्धतया मया उच्यते। तत्र प्रतिभायुतां वक्त्रादिवैशिष्ट्यात् यः अर्थः अन्यार्थदीपो अन्यार्थज्ञानजनने हेतुः भवति सः व्यापारः व्यक्तिः। व्यक्तिः नाम व्यञ्जना। येन व्यापारेण वक्त्रादिवैशिष्ट्यात् अर्धान्तरं शक्यार्थ लक्ष्यार्थ भिन्नम् अर्धान्तरं विद्यते सः व्यापारः व्यञ्जना इति। लक्षणावृत्तौ मुख्यार्थ बाधः अपेक्ष्यते। अत्र तावत् मुख्यार्थबाधः न अपेक्ष्यते। मुख्यार्थबाधनिरपेक्ष अर्थबोधजनकः व्यञ्जना व्यापारः। एवं लक्षणायां लक्षणावृत्तौ लक्ष्यार्थः मुख्यार्थसम्बद्धः भवति, परन्तु अत्र तावत् मुख्यार्थसम्बद्धः भवति, कदाचित् असम्बद्धः भवति, कदाचित् उभयसाधारणोऽपि भवति। नाम लक्षणावृत्त्यपेक्षया भेदप्रदर्शनार्थम् एतावन्ति विशेषणानि दत्तानि वर्तन्ते। लक्षणावृत्त्या व्यञ्जनावृत्तेः गतार्थता नैव भवति इति। मुख्यार्थबाध निरपेक्ष बोधजनकः मुख्यार्थ संबद्ध असंबद्ध साधारणः प्रसिद्ध अप्रसिद्धार्थ विषयकः वक्त्रादि वैशिष्ट्य ज्ञान प्रतिभाद्युद्बुद्धः संस्कार विशेषः। संस्कार विशेषः व्यञ्जना। संस्कार विशेषः केन केन उद्बुध्यते इत्युक्तौ वक्त्रादि वैशिष्ट्य ज्ञान
प्रतिभा वक्त्रादि वैशिष्ट्य ज्ञानवशात् प्रतिभावतां तादृशः संस्कार विशेषः उद्बुध्यते येन उद्बुध्यते सः व्यापारः व्यञ्जना विशेषः इति अत्र प्रतिपाद्यते। प्रतिपाद्युद्बुद्ध संस्कार विशेषः व्यञ्जना संस्कार विशेष एव व्यञ्जना व्यापारः। त्यक्त्यपेक्षया अत्र भेदः वर्तते। त्यक्तिः केवलं प्रसिद्धार्थविषयकः, व्यङ्ग्यार्थस्तावत् व्यञ्जना तावत् प्रसिद्ध अप्रसिद्धार्थविषयकत्वं व्यञ्जनायाः वर्तते। त्यक्त्या केवलं प्रसिद्ध एव अर्थः बोध्यते, परन्तु अनेन तावत् प्रसिद्धोपि अर्थः बोध्यते, अप्रसिद्धोपि अर्थः बोध्यते। तत्र कारणानि किमुक्तानि? वक्त्रादीनि, वक्तृबोद्धव्यकाकूनाम्। अत्र संग्रहेण किमुक्तं? वक्त्रादिवैशिष्ट्यात् इत्युक्तं। वक्त्रादिवैशिष्ट्यात् इति। वक्त्रादिवैशिष्ट्यं वक्तुः तात्पर्यं वर्तते अयमर्थः बोधनीयः इति। तेन तात्पर्येण वाक्यं प्रयुङ्क्ते तर्हि वक्तृवैशिष्ट्यवशात् वक्ता नाम कः? परप्रतिपत्तये परज्ञानार्थं यः वाक्यप्रयोगं करोति सः वक्ता। प्रकृते वक्ता कः भवति? कविः भवति। व्यञ्जना इत्युक्तौ प्रतिभाजुषाम् इत्युक्तं किल। अतः वक्ता कः भवति? नायकः भवति अथवा नायकादयः भवितुम् अर्हन्ति। नायकः, नायिका, दूती अथवा एतादृशाः। वक्ता इत्युक्तौ अस्मादृशाः न भवन्ति। कविः भवितुमर्हति। व्यङ्ग्यार्थ प्रतिपादन शैल्या लिखितुं कविः क्रान्तदर्शी, सः प्रभवति। अतः वक्ता कविः अथवा नायकादिः। अनन्तरं वक्तृवैशिष्ट्यं। वक्तृवैशिष्ट्यम् अनन्तरं किमस्ति? बोद्धव्यवैशिष्ट्यं। बोद्धव्यवैशिष्ट्यं बोधनीयः पुरुषः बोद्धव्यः। यं प्रति यः अर्थः बोधनीयः सः कविः पाठकान् प्रति कञ्चिदर्थं बोधयितुं चमत्कार परिपूर्णं रमणीयार्थप्रतिपादकः शब्दः काव्यं। रमणीयार्थप्रतिपादकत्वं रमणीयार्थप्रतिपादकशब्दसमुदायात्मकं काव्यम् इत्युक्तं। रमणीयार्थ केवलं रमणीयत्वं नाम लोकोत्तर जनकत्वं। लोकोत्तर आह्लादं जनयति तादृशी रमणीयता। तादृशी रमणीयता तत्र कैः कर्तुं शक्यते? कविभिरेव कर्तुं शक्यते। एवञ्च कवयः नाम वक्तारः किं कुर्वन्ति? एते पाठकाः वर्तन्ते, तेषां कृते रमणीयः अर्थः बोधनीयः, तत्प्रतिपादकशब्दप्रयोगः मया कर्तव्यः इति धिया श्लोक तत्र गद्यकाव्यं वा पद्यकाव्यं वा चम्पूकाव्यं वा एवं रीत्या तत्र रचनां करोति। गद्यकाव्येषु कादम्बर्यादयः अत्यन्तं रमणीयभूताः एवं अभिज्ञानशाकुन्तलादयः नाटकाः एवं काव्यमित्युक्तौ रघुवंशादयः मेघसन्देशादयः चम्पूकाव्यं। चम्पूकाव्यं नाम गद्यपद्यमिश्रितं चम्पूकाव्यम् इत्यभिधीयते। उभयं मिलित्वा वर्तते, तत्तु चम्पूकाव्यम् इत्युच्यते। एतत् सर्वं किमर्थं कविभिः तत्र प्रस्तूयते इत्युक्तौ संहृदयानां कृते कश्चन रमणीयः अर्थः बोधनीयः इति धिया कविभिः लिख्यते। एवञ्च
बोद्धव्य बोद्धव्यवैशिष्ट्यात् बोधनीयपुरुषवैशिष्ट्यात् वक्तृवैशिष्ट्यात् तत्र व्यङ्ग्यार्थस्य भानं भवति। वक्ता इत्युक्तौ कवि नायकादयः इत्युक्तं। बोद्धव्यवैशिष्ट्यम् इत्युक्तं बोद्धव्यः कः भवितुमर्हति? यः तत्र चमत्कारं न वाञ्छति, केवलं शक्यार्थमेव गतोस्तमर्कः सूर्यास्तमयः जातः भवतु तावन्मात्रमेव वाञ्छते, तत्कृतेन ये रमणीयम् अर्थं सम्पादयितुम् इच्छन्ति तादृशाः सहृदयाः अत्र बोद्धव्यपदेन उच्यन्ते। बोद्धव्यवैशिष्ट्यम्। अनन्तरं काकुवैशिष्ट्यं। काकुः काकुः नाम ध्वनेः विकारः। प्रायशः कोर्टु मध्ये काकुस्वरः तत्र तत्र उपयुज्यते। तत्र भगवद्गीतायां प्रमाणं कार्यम् इति वदति इति चिन्तयामः। सः भगवद्गीतायां प्रमाणं करोति। कथं प्रमाणं करोति? भगवद्गीता मम प्रमाणभूता एवं कथयति। तत्र स्वरः वर्तते काकुस्वरः। अहं गच्छामि वा इति, गच्छामि वा इति काकुस्वरः। अहं गच्छामि इत्युक्तौ अवश्यं गच्छामि, गच्छामि इति भङ्ग्यन्तरेण कञ्चित् स्वरं कञ्चित् ध्वनिं प्रयुङ्क्ते, ध्वनिविशेषं प्रयुङ्क्ते। अर्थात् गच्छामि इत्युक्तौ न गच्छामि, गन्तुं न प्रभवामि। गीतायाम् अहं गीताप्रमाणभूता इति एवं किञ्चित्। अर्थात् सः सत्यं वदति वा असत्यं वदति वा, सत्यं वदति वा असत्यं वदति वा कोऽपि न जानाति, असत्यमेव वदति। सिद्धान्ते तावत् असत्यमेव वदति। एवमेव काकुः ध्वनेः तत्र वेणीसंहारे मध्नामि कौरवशतं भीमः स्वकीयम् औद्धत्यं प्रकटयति। मध्नामि कौरवशतं, कौरवशतं न मध्नामि, न मध्नामि, कौरवशतं न मध्नामि इत्युक्तौ नैव करो, कौरवशतं न मध्नामि, न मध्नामि, न मध्नामि, अवश्यं मध्नामि। संहारः अत्यन्तम्, अत एव वारं वारं मया उच्यते, साहित्यज्ञानं वैयाकरणानां कृते अत्यन्तम् आवश्यकम् इति। एवञ्च काकुः नाम ध्वनेः विकारः। काकु वाक्यसन्निधिः, वाक्यवैशिष्ट्यं। वाक्यवैशिष्ट्यं इत्युक्तौ वाक्यवैशिष्ट्यं देवदत्तः तण्डुलं भजति, देवदत्तः ग्रामं गच्छति, तत्र किमपि कापि शोभा वर्तते वा? यः कोऽपि भङ्ग्यन्तरेण अर्थः प्राप्तुं शक्यते वा? न, तादृशं न। रमणीयार्थप्रतिपादकशब्दसमुदायात्मकं यद्वाक्यं वर्तते तद्वाक्यवैशिष्ट्यात् व्यङ्ग्यार्थः लभ्यते। एवञ्च वाक्यवैशिष्ट्यम्। एवमेव तदनन्तरं वाच्यसन्निधिः। वाच्यं वाच्यवैशिष्ट्यात्, वाच्यवैशिष्ट्यात्, वाच्यवैशिष्ट्यं शक्यार्थकथने एव शक्यार्थबोधे एव अत्र अन्योपि अर्थः प्राप्यते इति सहृदयः चिन्तयति। यदि पचति इत्युक्तौ तत्र अन्यर्थः वर्तते इति भावना अस्माकं जायते वा? न जायते। पचति पाकक्रिया प्रवर्तते, तावन्मात्रमेव। तथा नास्ति। यदि सूर्यः अस्तमेति, सूर्यः अस्तमेति मयापि दृश्यते, तमः आगच्छति, सूर्यमस्तमेति इति पुनः वक्तव्यं वा? परन्तु सूर्यः अस्तम् एति इत्युक्तम्। अर्थात् अत्र कश्चन रमणीयः अर्थः वर्तते, निगूढः अर्थः वर्तते इति सहृदयः जानाति। तदर्थमेव तत्र वाक्यवाच्य। तदनन्तरम् अन्यसन्निधिः, अन्यस्य सन्निधिः।
अत्र एतावत्पर्यन्तं किमुक्तं वक्ता वक्ता बोद्धव्यः उभयभिन्नस्य सन्निधिः वक्तृबोद्धव्य बोद्धव्य भिन्नस्य सन्निधिः सामीप्यं कश्चन तस्य उदाहरणं वदामि कश्चन यदि कश्चन कविः वर्तते अथवा अवधानकर्ता वर्तते सः कीदृशानि वचनानि प्रयुङ्क्ते परिहासवचनानि प्रयुङ्क्ते वारं वारं स्वभावोक्तिरेव स्वभावोक्तिरपि परिहासवचनैः स्वाभिप्रायं प्रकटयति यः शृणोति सोऽपि सहृदयः यदि तस्य कुतः एवं अप्रस्तुतं प्रस्तौति इति यदि भावना आगच्छति चेत् तर्हि तस्य व्यङ्ग्यार्थभानं नैव भवति किन्तु तत्र अन्यसन्निधिः अन्यस्य अयं सहृदयः सोऽपि सहृदयः तस्य सामीप्यवशात् अपि व्यङ्ग्यार्थस्य भानं भवति अन्यसन्निधेः एवं प्रस्तावदेशकालादेः प्रस्तावः प्रस्तावः प्रकरणं ह्यः उक्तं सैन्धवमानया इत्युक्तं तत्र किं प्रकरणं भवति युद्धप्रकरणं वा भोजनप्रकरणं वा तत् प्रकरणं विचिन्त्य कः अर्थः ग्राह्यः इति चिन्तयति एवञ्च प्रकरण प्रस्ताववैशिष्ट्यात् प्रस्तावः प्रकरणवैशिष्ट्यात् एवं देशः देशवैशिष्ट्यात् देशः तस्य उदाहरणानि काव्यप्रकाशे द्रष्टव्यानि एवं कालवैशिष्ट्यात् कालः कालः कालवैशिष्ट्यं वसन्तर्तौ कोकिलः इत्युक्तं वसन्तर्तौ मधुना मत्तः कोकिलः वसन्तर्तौ कोकिलः इति यदि कालः तत्र उन्नीयते तर्हि कोकिलस्य मादकताशक्तिः तत्र वियुज्यते एवं रीत्या लघु उदाहरणं प्रदर्शितं परन्तु सुन्दराणि उदाहरणानि वर्तन्ते कालः कालः नाम वसन्तादिः वसन्तादिः कालः प्रस्तावदेशकाल आदि वर्तते आदिग्रहणम् आदिग्रहणं नाम आदिपदेन किं ग्राह्यं मया एतत् प्रदर्शितं यशस्वी एतत् प्रदर्शितं सः किं जानाति ओहो गुरुः किञ्चित् अन्यदपि बिस्कट् वाञ्छति इति तस्य मनसि आगच्छति एतत् चेष्टा चेष्टयापि कश्चन नूतनः अर्थः आगच्छति एतत् पर्याप्तं भोजनम् एतत् पर्याप्तम् इति एवं सूचितम् ओहो अल्पम् एव अयं वाञ्छति अधिकं न वाञ्छति इति चेष्टादिवशादपि व्यङ्ग्यार्थस्य चेष्टादिवैशिष्ट्यादपि व्यङ्ग्यार्थस्य भानं येन व्यापारेण भवति सः व्यापारः व्यञ्जनाव्यापारः इति काव्यप्रकाशकृत सुष्ठु सोदाहरणं प्रदर्शितं वर्तते नागेशभट्टेन तदेव संग्रहतया वक्त्रादिवैशिष्ट्यात् तावन्मात्रं संग्रहतया प्रतिपादितं वर्तते तत्र योऽर्थस्य अन्यार्थधीहेतुः व्यापारः व्यक्तिरेव सा वाच्यलक्ष्य व्यतिरिक्तः यः अर्थः वाच्यलक्ष्य व्यतिरिक्तः अर्थः तस्य हेतुः भवति यः व्यापारः सः व्यापारः व्यञ्जनाव्यापारः इति तत्र कालः इत्युक्तं किल कालवैशिष्ट्यात् वाच्यस्य तत्र व्यञ्जनाद्विधा वर्तते शाब्दी व्यञ्जना आर्धी व्यञ्जना इति शाब्दी व्यञ्जना आर्धी व्यञ्जना आर्धी व्यञ्जना विषये एते अर्धस्य व्यञ्जकत्वम् उक्तम् अत्र विषये वक्त्रादिवैशिष्ट्यानि सहकार्यकारणानि भवितुम् अर्हन्ति शाब्दी व्यञ्जना शब्दस्य व्यञ्जकत्वं साक्षात् शब्द एव व्यञ्जकः भवति शब्दस्य व्यञ्जकत्वं
आर्धीभावनायाम् आर्धीव्यञ्जनायाम् अर्धस्य व्यञ्जकत्वम् एवं रीत्या व्यञ्जनायाः शाब्दीव्यञ्जना आर्धीव्यञ्जना इति द्विविधा वर्तते। तत्र वाच्यस्य व्यञ्जकत्वम् अर्धस्य व्यञ्जकत्वम् इत्युक्तं किल, तस्य कृते एकम् उदाहरणं प्रदर्शयामि। एकम् उदाहरणं मम्मटः इत्युक्तौ सरस्वत्याः अवतारभूतः इति आलङ्कारिकानां विश्वासः, यथा वैयाकरणानां नागेशभट्टः एवम् आलङ्कारिकानां मम्मटभट्टः। मम्मटेन सुष्ठु यद्यत् प्रतिपादनीयं तत्सर्वं सुष्ठु प्रतिपादितं दशसु उल्लासेषु काव्यप्रकाशे। तत्र उद्धृतः एकः श्लोकः, गुरुजनपरवश प्रिय किं भणामि तव मंदभागिनी अहम अद्य तत्र नास्ति मयेव चमत्कारार्थम् इति न, एतदपि ज्ञातव्यम् इति धिया मया उच्यते। एकः श्लोकः, अद्य प्रवासं व्रजसि व्रज स्वयमेव श्रोष्यसि करणीयम्। अलङ्कारशास्त्रमित्युक्तौ नायकः नायिका पात्रद्वयमेव वर्तते, पात्रद्वयं। तत्र नायिका नायकं प्रति वदति, नायकः परदेशं प्रति गन्तुम् इच्छति। कुतः? फोन् आगतम्, अतः गन्तव्यं। पिता आह्वयति अथवा माता आह्वयति इत्युक्तौ गन्तव्यं किल, परदेशे वर्तते उभौ नायिका नायकौ। तत्र यदि गन्तुं सर्वं सूट्केस् सर्वं सज्जीकृतं गन्तुम् आरब्धः, बहिः न गतवान्, अन्तः एव वर्तते, गन्तुम् उद्युक्तः, तदानीं नायिका कथयति नायकं प्रति, गुरुजनपरवश, भवान् गुरुजनपरवशः, यतः मातुः अथवा पितुः अथवा वृद्धानां वचनम् अवश्यं श्रोतव्यम्, अवश्यं भवान् तद्वचनं शृणोति, अत्यन्तं विनीतः भवान् गुरुजनपरवश। परवश, हे प्रिया, किं भणामि, अहं किं वक्तुं वदामि, किं भणामि तव, त्वत्कृते अहं किं भणामि, किमपि न। मंद एकमपि वक्तुम् अहं पारयामि, मंदभागिनी अहम्, अहं मंदभागिनी मंदभाग्यशालिनी अहम्, अहो मे भाग्यम्, इतोपि किमपि वक्तुं नावशिष्यते। अद्य प्रवासं व्रजसि, अद्य कुत्र गच्छसि, प्रवासं व्रजसि, प्रवासं नाम परदेशं गच्छसि, गच्छसि व्रज गच्छ, स्वयमेव श्रोष्यसि करणीयं गच्छ, तत्रैव फोन् द्वारा एकं वचनं श्रोष्यसि शृणोषि, तदेव वदति स्वयमेव। तस्मिन् काले फोन् न सन्ति किल, अतः दूत्या श्रोष्यसि, स्वयमेव श्रोष्यसि करणीयं, मया यद्यत् आचरणीयं, यद्यत् मया क्रियते तत् भवान् अवश्यं श्रोष्यसि इत्युक्तम्। किमर्थं? वाच्यार्थः वर्तते, गच्छ, परदेशं गच्छ, भवान् विनयसम्पन्नः, हे प्रिया त्वं परदेशं गच्छ, तावन्मात्रमस्ति। अत्र वाच्यार्थः स्वयमेव श्रोष्यसि करणीयं, मया यद्यत् करणीयं कर्तव्यं तत् श्रोष्यसि। अग्रिमकाले भविष्यत्कालः, इदानीं नैव वदति, इदानीं वदति चेत् तर्हि वाच्यार्थः भवति, सौन्दर्यं नास्ति। अत्र वाच्यार्थेन कोऽयं चमत्कारः अर्थः लभ्यते इत्युक्तौ, भवान् गच्छतु, गमनानन्तरं मम आत्मा प्राणत्यागः किल, श्रोष्यसि, प्राणत्याग एव अवश्यं श्रुति। यद्यत् करणीयं किं करोति तदपेक्षया,
अन्यत् किं नैव करोति किल प्राणान् त्यजति इत्युक्तौ आत्महत्यां करोति इति न तत्र नायकः नास्ति इति वियोगेन स्वयं प्राणान् त्यक्ष्यति इति अयं व्यङ्ग्यार्थः कथं लब्धः वाच्यार्थवशात् अत्र वाच्यार्थस्य व्यञ्जकत्वं किम् अयं व्यङ्ग्यार्थः अनुमानप्रमाणेन लभ्यते वा इत्युक्तौ नैव लब्धुं शक्यते किन्तु व्यञ्जनाव्यापारेणैव लब्धुं शक्यते अयम् अत्र नायकः अत एव वक्तृवैशिष्ट्यमित्युक्तं वक्ता नायिका बोद्धव्या नायिका अत्र यदि सामान्यजनः भवति तर्हि व्यङ्ग्यार्थबोधः तस्य न भवति तर्हि परदेशं गच्छति इदानीं तस्य व्यङ्ग्यार्थबोधः जातः अहो इति परदेशगमनं तेन परित्यक्तम् इति अत्र नास्ति परन्तु अस्माभिः सम्भावनीयम् इति एतादृश चमत्कारः व्यङ्ग्यार्थस्थले तत्र वर्तते एवञ्च मुख्यार्थबाध निरपेक्ष बोधजनकः मुख्यार्थबाधं निरपेक्ष्य बोधं जनयति व्यञ्जनाव्यापारः एवं मुख्यार्थसम्बद्धः भवति मुख्यार्थ असम्बद्धः भवति एवं मुख्यार्थसम्बद्ध असम्बद्ध उभय साधारणोऽपि भवति विषयकः वक्त्रादिवैशिष्ट्यज्ञान प्रतिभाद्युद्बुद्ध संस्कार विशेषः व्यञ्जना इति तर्हि वैयाकरणैः व्यञ्जनावृत्तिः अङ्गीकृता वा तत्र किमपि उदाहरणं वर्तते वा इत्युक्तौ तदपि अत्र प्रदर्श्यते अत एव निपातानां द्योतकत्वं द्योतकत्वं नाम व्यञ्जकत्वमेव निपातानां द्योतकत्वं किं नाम द्योतकत्वं तत्र परपदं यद्वर्तते परपदगत शक्त्युद्बोधकत्वं भवति भवति इत्युक्तौ सत्ता प्रभवति इत्युक्तौ उत्पद्यते उत्पद्यते इति उत्पत्तिरूप अर्थः केन लभ्यते प्र इति उपसर्गबलात् प्र इति उपसर्गः तमर्थं व्यञ्जयति उत्पत्तिरूपार्थं धातुना व्यञ्जयति तत्र सहकारिकारणं भवति प्र इति उपसर्गः एवञ्च उपसर्गाणां द्योतकत्वम् इत्युक्तं प्र इत्युपसर्गेण उत्पत्तिरूपार्थः नैव लभ्यते उपसर्गेण धात्वर्थः बलादन्यत्र नीयते प्रहार आहार संहार विहार परिहारवत् ध्वनिधातुः एक एव बहवः उपसर्गाः संयोजिताः बहवः अर्थाः तेन तत्र लभ्यन्ते अतः उपसर्गाणां द्योतकत्वं निपात उपसर्गाः इत्युक्तौ निपातानाम् अथवा उपसर्गाणां द्योतकत्वं नाम स्वसन्निहित पदगत शक्तेः शक्त्युद्बोधकत्वम् तत्र द्योतकत्वं तदेव व्यञ्जकत्वम् इत्युच्यते एवमेव स्फोटस्य च व्यङ्ग्यता स्फोटस्य व्यङ्ग्यता तत्र व्यञ्जकत्वमुक्तं व्यङ्ग्यत्वम् उक्तं वा इत्युक्तौ वैयाकरणमते स्फोट एव मुख्यः शब्दः स्फोटः व्यक्तः भवति व्यङ्ग्यः भवति केन व्यज्यते इत्युक्तौ प्राकृतध्वनिना व्यज्यते प्राकृतध्वनिः इत्युक्तौ वाचः चतस्रः भवन्ति परा पश्यन्ति मध्यमा वैखरी इति तत्र मतभेदः वर्तते नागेशभट्टस्य एवं पाणिनीय शिक्षानुसारं मया स्फोटः कथम् अभिव्यज्यते इति अहं प्रदर्शयामि तत्र प्राणवायुः शरीरान्तःसञ्चारी तर्कसङ्ग्रहे शरीरान्तःसञ्चारी प्राणवायुः शरीरस्य आक्सिजन्
शरीरे सर्वेपि सर्वत्र वर्तते, प्राणवायुः सर्वत्र वर्तते, परन्तु नाभेः अधोदेशे यत् तत्र तदेव मूलकमलम् इत्युच्यते, तदेव तस्मिन् कमले तस्मिन् आधारप्रदेशे विद्यमानः प्राणवायुः तत्र वर्तते। तत् कमलं मुकुलितावस्थायां वर्तते। एवं यदि पद्मं मुकुलितं भवति, यदि विकसितं भवति एवं वर्तते, यदि मुकुलितं भवति एवं भवति। मुकुलितं भवति चेत् तर्हि क्लोज्ड् प्राणवायुः वर्तते। यदा वक्ता कश्चन परस्मै कृते कश्चन बोद्धव्यः इति कञ्चन प्रयत्नं करोति। मदीयः शिष्यः वर्तते, शिष्याय कृते किञ्चित् वक्तव्यं, हे शिष्य गामानय इति वक्तव्यम् इति भावना जाता। नाम तदर्थं शब्दप्रयोगः अपेक्ष्यते। शब्दप्रयोगार्थं किं कार्यं? कश्चन प्रयत्नः कार्यः। कश्चन प्रयत्नः, यदा प्रयत्नेन यदा यत्नं करोति, यत्नेन संस्कृतः भवति, अर्थात् चलनम् आगतं। तत्र मुकुलितपद्मे चलनम् आगतं। यदा चलनम् आगतं तत् विकसितं जातं। यदा विकसितं जातं प्राणवायुः उपरि आगतः। यदा प्राणवायुः उपरि कथम् आगच्छति? नाभिप्रदेशं प्रति आगच्छति, हृदयदेशं प्रति आगच्छति, कण्ठदेशं प्रति आगच्छति, मुखप्रदेशं प्रति आगच्छति, एवं गच्छति स्म, उपरि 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 गच्छति स्म। तत्र नाभेः प्रदेशे तत्र एकैकस्यां दशायाम् एकैकस्मिन् स्थाने एकैकशब्देन व्यवहारः वर्तते। यत्न संस्कृतः पवनः प्राणवायुः यदा नाभिदेशम् आगच्छन् वर्तते तदानीं तस्य परा इति नाम। तदुत्तरं पश्यन्ति, परा इत्युक्तौ पराख्यं ब्रह्म, अनादिनिधनं ब्रह्म, शब्दतत्त्वं यदक्षरं तदेव पराख्यं ब्रह्म। भर्तृहरिणा प्रथमकारिकायां प्रतिपादितं यद्वर्तते स्फोटः अन्यः, ब्रह्म पदार्थः अन्यः। पराख्यं यद् ब्रह्म वर्तते तदेव स्फोटपदेन उच्यते, परन्तु सः अर्थबोधकः न भवति, केवलं निरवयवः, निर्गुणः, निराकारः। परावाक् योगिभिरपि ज्ञातुं नैव शक्यते। तादृशी भवति परावाक्। तदनन्तरं परा विवर्तते पश्यन्ती रूपेण। परा हृदयदेशम् आगच्छति, परा पश्यन्ति, हृदयदेशे आगतः प्राणवायुः सः पश्यन्ति इत्युच्यते। पश्यन्ति वाक् तावत् योगिभिरपि ज्ञातुं शक्यते। योगिमात्रैकवेद्या पश्यन्ति वाक् अस्माभिः ज्ञातुं न शक्यते। समाध्यवस्थायां योगिभिरेव ज्ञातुं शक्यते। पश्यन्ति तदपि निर्विकल्पकं ज्ञानं द्विविधं, सविकल्पकं निर्विकल्पकं। सविषयकं ज्ञानं सविकल्पकं, निर्विषयकं ज्ञानं निर्विकल्पकं। निर्विकल्पकं ज्ञानं समाध्यवस्थायां वर्तते, तदेव पश्यन्ति। तदनन्तरं कण्ठदेशं प्रति आगच्छति। तस्याः बहिः नागतः, तस्याः मध्यमा इति नाम। मध्यमायाः वाचः स्फोटः इति व्यवहारः। मध्यमानादस्य स्फोटः इति व्यवहारः। मध्यमा वाक् तावत् अस्माभिरपि स्वयं श्रोतुं शक्यते, परैः श्रोतुं न शक्यते। अस्माभिः स्वयं श्रोतुं शक्यते, आत्मना श्रोतुं शक्यते। कथम् इत्युक्तौ यदि कर्णपिधानं भवति, कश्चित् ध्वनिः आगच्छति, पश्यन्तु, यदि कर्णपिधानं क्रियते कश्चित् ध्वनिः अन्तः भवति, स च सा मध्यमा वाक् भवति। अथवा जपकाले अन्तः एव जपं कुर्मः, सापि मध्यमा वाक्।
ततः परं कण्ठदेशतः अयं प्राणवायुः कण्ठदेशतः उपरि गच्छति। यावत्पर्यन्तम् आगच्छति अत्यन्तं वेगेन। एकस्मिन् क्षणे कति वाक्यानि अस्माभिः उच्यन्ते, कियान् वेगः अपेक्ष्यते। यावान् वेगः प्राणवायोः वर्तते तावता वेगेन वयं वक्तुं प्रभवामः। यदि अस्माकं तादृशः प्रयत्नः नास्ति तर्हि तेन वेगेन प्राणवायुः उपरि आगन्तुं नैव प्रभवति, वेगेन वक्तुं नैव पारयामः। अत्यन्तं यदा मनसः वेगः वर्तते तद्वत् ततोप्यधिकतया उपरि आगच्छति। यदा वेगेन आगच्छति प्राणवायुः उपरि गन्तुं नैव शक्यते। यदा एतावत्पर्यन्तम् आगतं तस्य ताडनं जातं, प्राणवायोः ताडनं जातं। यदा वायोः ताडनं जातं ते शिथिलाः भूताः, पार्टिकल्स् शिथिलाः, एक कणकणरूपेण शिथिलाः सम्पन्नाः। एक एव प्राणवायुः बहुरूपतया विभक्तः वर्तते। बहुरूपतया विभक्तः प्राणवायुः पुनः उपरि गन्तुं न समर्थः, पुनः कुत्र आगच्छति? अन्तः आगच्छति। अन्तः कुत्र प्रविशति? मुखे प्रविशति। पुनः अधः नैव गच्छति, मुखे प्रविशति। मुखे स्थानानि सन्ति, स्थानेषु प्रविशति। यस्मिन् स्थाने वायु कणः, वायु सूक्ष्मवायुः प्रविशति तत्तद्वर्णाः तत्र तत्र निष्पन्नाः भवन्ति। यं वाक् यदा निष्पन्नाः भवन्ति, निष्पन्नाः शब्दाः ध्वन्यात्मकाः शब्दाः, तस्य वैखरी वाक् इति नाम। वैखरी वाक् बाह्यैः श्रोतुं शक्यते। यदा वैखरी वाक् श्रुता तेन भवतां हृदये विद्यमाना अन्तस्था मध्यमा वाक् अभिव्यज्यते। अतएव भवतां कृते तद्वाक्यस्य तत्पदस्य वा अर्थबोधः जायते। इयं प्रक्रिया पाणिनीय आत्मा मनसा संयुज्यते मन एवं पाणिनीय शिक्षानुसारं यं प्रक्रिया। एवञ्च स्फोटस्य व्यञ्जकः, एतत् सर्वं किमर्थम् उक्तं? स्फोटः व्यङ्ग्यः भवति, स्फोटः व्यङ्ग्यः भवति, व्यञ्जकः भवति प्राकृतध्वनिः, वैखरीध्वनिर्भवति। अतएव तदेव तत्र प्रमाणतया प्रदर्शितं वर्तते। स्फोटस्य च व्यङ्ग्यता हर्यादिभिरुक्ता। न केवलं मया उक्तं, ब्रह्मकाण्डे वाक्यपदीये महता ग्रन्थसन्दर्भेण स्फोटस्य प्राकृतध्वनिव्यङ्ग्यत्वं भर्तृहरिणा उपपादितं वर्तते इति नागेशभट्टेन अत्र उपपाद्यते। हर्यादिभिरुक्ता। एवञ्च वैयाकरणमतेपि व्यञ्जनावृत्तेः आवश्यकता वर्तते इति एतावत्पर्यन्तं प्रतिपाद्य तत्र मूलमपि प्रदर्शितं वर्तते। द्योतकत्वञ्च निपातानां द्योतकत्वम् इत्युक्तं। किं तद् द्योतकत्वं? मया उक्तं द्योतकत्वं नाम व्यञ्जकत्वम् इत्यभिप्रायेण उक्तमिति। तदेव अत्र उच्यते। स्वसमभिव्याहृत पदनिष्ठ शक्तिव्यञ्जकत्वं प्रपचति। पचति इत्युक्तौ येन केनापि रूपेण पचति। प्रपचति इत्युक्तौ अत्यन्तम् ओहो विऐपि आगतम्, अतएव जागरूकतया पाकक्रिया कर्तव्या। यदि वयं चेत् तर्हि पाकक्रिया सामान्यतया प्रचलति। यदि गृहं प्रति अतिथिः आगच्छति तर्हि शाकपाकादिकं कथं वर्तते? स्वीट् वर्तते, हाट् वर्तते। प्रपचति विशेषरूपेण पचति। अत्र प्रपचति, पचति इत्युक्तौ विक्लिच्छ अनुकूलः व्यापारः। प्रपचति इत्युक्तौ विशेषरूपेण विक्लिच्छ अनुकूलः व्यापारः। अत्र स्वम् इत्युक्तौ स्व
इत्युक्तौ प्र इति उपसर्गः समभिव्याहृत पदं पचति प्र उपसर्गः तत् समभिव्याहृतं पदं किं भवति पचति इति भवति तादृश पचति पदनिष्ठ शक्ति व्यञ्जकत्वं नाम शक्तेः उद्बोधकत्वं पचति इत्युक्तौ सामान्यपाकक्रिया न किन्तु विशेषपाकक्रिया इति पचति शब्दनिष्ठ अर्थं व्यञ्जयति प्र इति उपसर्गः एवञ्च उपसर्गाणां द्योतकत्वं नाम व्यञ्जकत्वम् इति वैयाकरणानामपि एतत् स्वीकारः आवश्यकः वैयाकरणानामपि एतत् स्वीकारः नाम व्यञ्जनायाः स्वीकारः वैयाकरणानामपि आवश्यकः व्यञ्जनावृत्तिः अपेक्ष्यते एषा च शब्द तदर्थ पद पदैकदेश वर्ण रचना चेष्टादिषु सर्वत्र तथैव अनुभवात् व्यञ्जकत्वं कुत्र कुत्र वर्तते इत्युक्तौ तदत्र प्रतिपाद्यते शब्द व्यञ्जकत्वं शब्दे वर्तते अर्धे वर्तते पदे वर्तते पदैकदेशे वर्तते वर्णे वर्तते रचनायां वर्तते चेष्टादिषु काल चेष्टा कालः इत्यादिषु सर्वत्र तथैव अनुभवात् अनुभवः कस्य सहृदयस्य आलङ्कारिकाः वारं वारं वदन्ति व्यङ्ग्यार्थबोधः सहृदयहृदयैकसंवेद्यः यदि व्यङ्ग्यार्थबोधः भवतः न भवति चेत् भवान् सहृदयः न सिद्धान्तः सहृदये अत एव अस्माभिः किं वक्तव्यम् अहं मम व्यङ्ग्यार्थबोधः जातः कुतः अहं सहृदयः इति वक्तव्यं व्यङ्ग्यार्थबोधार्थं बहूनि सहकारी कारणानि वर्तन्ते तत्र तावत् साहित्यज्ञानं मुख्यं कारणं तथैव अनुभवात् वक्त्रादिवैशिष्ट्यज्ञानञ्च वक्त्रादिवैशिष्ट्यज्ञानं तर्हि वक्त्रादिवैशिष्ट्यं किमर्थम् इत्युक्तौ वक्त्रादिवैशिष्ट्यज्ञानञ्च व्यङ्ग्यविशेषबोधे व्यङ्ग्यार्थबोधे विशेषरूपः यः व्यङ्ग्यार्थः वर्तते तद्बोधे सहकारी इति न सर्वत्र तदपेक्षा सर्वत्र अर्थात् यत्र विशेषरूपेण व्यङ्ग्यार्थः अपेक्ष्यते तर्हि वक्त्रादिवैशिष्ट्यं तत्र सहकारित्वेन अपेक्ष्यन्ते सामान्यतया यदा गतोस्तमर्कः इत्यत्र यदा व्यङ्ग्यार्थः तत्रादि वक्त्रादिवैशिष्ट्यस्य अपेक्षा नास्ति सामान्यतया तत्र व्यङ्ग्यार्थबोधः जायते वक्त्रादिवैशिष्ट्यज्ञानञ्च व्यङ्ग्यविशेषबोधे सहकारी इति न सर्वत्र तदपेक्षा सर्वत्र व्यङ्ग्यार्थबोधे सर्वत्र सहकारिकारणानाम् अपेक्षा नास्ति इति अन्यत्र विस्तरः अन्यत्र इत्युक्तौ नागेशभट्टस्य लघुमञ्जूषायाम् अन्यत्र इत्युक्तौ वस्तुतः लघुमञ्जूषायां न काव्यप्रकाशादिग्रन्थेषु विस्तृततया विवेचितः यत्तु तार्किकाः समापयामः पञ्चदशनिमेषाः अपेक्षिताः न ततः पूर्वमेव समापय यत्तु तार्किकाः लक्षणैव गतार्था व्यञ्जना पूर्वमेव नैयायिकमतं मया प्रदर्शितं वर्तते नास्ति लक्षणैव गतार्था व्यञ्जना अनुमानप्रमाणे इति नास्ति किल लक्षणैव गतार्था व्यञ्जना तत्र व्यङ्ग्यार्थः लक्ष्यार्थाद् अनतिरिक्त एव भवतु लक्षणैव व्यङ्ग्यार्थ लक्षणाव्यापारेणैव व्यङ्ग्यार्थभाणं भवति न सा स्वीकार्या इत्याहुः वस्तुतः तार्किकानां मते एतन्न अर्थात् लक्षणयापि गतार्थयितुं शक्यते विशेषरूपेण अनुमानप्रमाणेनैव गतार्थयितुं
शक्यते तन्न लक्षणायाः मुख्यार्थ बाधपूर्वक लक्ष्यार्थबोधकत्वात् लक्षणायाः प्रवृत्तिः कुत्र यत्र मुख्यार्थस्य बाधः वर्तते अर्थात् अन्वयस्य अनुपपत्तिः वर्तते तत्रैव लक्षणायाः प्रवृत्तिः प्रकृते मुख्यार्थबाधः नास्ति अन्वय अनुपपत्तिः नास्ति यदि अन्वय अनुपपत्तिः नास्ति तर्हि लक्षणायाः प्रवृत्तिः इति कथं वक्तुं शक्यते लक्षणायाः मुख्यार्थबाधपूर्वक लक्ष्यार्थबोधकत्वात् मुख्यार्थबाधं विना लक्ष्यार्थबोधकत्वं तत्र कर्तुं नैव शक्यते मुख्यार्थ संबद्ध अर्थस्यैव लक्षणायाः बोधकत्वात् अपरोपि हेतुः वर्तते लक्षणा तावत् मुख्यार्थ संबद्धा भवति गंगायाम् अग्निर्माणवकः अग्नि गौणीलक्षणा भवतु गंगायां घोषः तत्र तास्यात् ताद्धर्म्यात् तत्सामीप्यात् एतादृश धर्माः यत्र वर्तन्ते तत्रैव लक्षणया लक्ष्यार्थबोधः कर्तुं शक्यते नाम शक्यार्थस्य लक्ष्यार्थस्य च सामीप्यादि सम्बन्धः अपेक्ष्यते तदतिरिच्य मुख्यः प्रसिद्धः अर्थः अपि अत्र अपेक्ष्यते मुख्यार्थ संबद्ध अर्थस्यैव बोधकत्वात् मुख्यार्थ असंबद्ध अर्थः तत्र नैव बोध्यते व्यञ्जनास्थले तावत् मुख्यार्थ संबद्धः बोध्यते मुख्यार्थ असंबद्धोऽपि बोध्यते बोधकत्वात् व्यञ्जनायाः अतधात्वेन अर्थात् मुख्य अतधात्वेन नाम तधात्वं नास्ति मुख्यार्थ संबद्धत्वं नास्ति मुख्यार्थ बाधः नास्ति अतः तदनन्तर्भावात् लक्षणया गतार्थत्वाभावात् अत्र व्यञ्जन अतिरिक्ता वृत्तिः लक्षणया व्यञ्जनायाः गतार्थता नास्ति इति दिक् इत्युक्तौ दिगर्थः नागेशस्य यत्र दिक्पदं प्रयुज्यते तत्र विशेषः अर्थः अस्वारस्यं वा कदाचित् प्रकटे एतत् किमर्थमुक्तम् इत्युक्तौ अनन्तरग्रन्थेषु शेखरादिषु उत्तरकाले दिक् इत्युक्तौ तत्र अस्वारस्यं प्रकटितम् अथवा इतोपि विशेषः प्रकटितः इत्यर्थः सूचनार्थं दत्तम् इति वा इतोपि समाप्तं वा इति वृत्तिविचारः वृत्तिः का नाम वृत्तिः शाब्दबोधजनक पदपदार्थ संबंधः नैव विस्मर्तव्यम् वृत्तिः शक्तिरपि वृत्तिर्भवितुमर्हति यदि सामान्यतया उच्यते चेत् वृत्तिः नाम पदपदार्थ शाब्दबोधजनक पदपदार्थ संबंधः वृत्तेः त्रैविध्यं त्रिविधा वृत्तिः चिन्तनं कृतम् शाब्दबोधजनक पदपदार्थ संबंधः शाब्दबोधजनक पदपदार्थ संबंधः सर्वेषामपि आवश्यकं आलङ्कारिकाणाम् आवश्यकं नैयायिकानामपि आवश्यकं वृत्तिविचारः सर्वत्र आगच्छति अभिधा लक्षणा व्यञ्जना इति सर्वैरपि उच्यते इतोपि उद्देशत्रयमस्ति वा पूर्वमेव